योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम् अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः अनवरतस्मरणीयाः एतस्य प्रभासतीर्थस्य अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्रीसोमनाथचरणाः भगवन्तः पुराणपुरुषोत्तमाः अस्माकं सद्गुरवः पूज्याः गुरवः तथा च शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः संस्कृतभाषानुरागिणः सद्ग्रन्थं सेवमानाः भवन्तः सर्वेपि सज्जनाः स्वजनाः भगवतः पुराणपुरुषोत्तमस्य कृपाप्रसादेन विभोर्वात्सल्येन अद्य पुनरेकवारं चैत्रमासे शुक्लपक्षे सप्तम्यां भृगुवासरे एतदनुसारं एप्रिल मासस्य चतुर्थे दिनाङ्के पञ्चविंशति-उत्तर-द्विसहस्रतमे वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अस्माभिः अवसरः सम्प्राप्तः। इदमस्ति अस्माकं समेषां परमं सौभाग्यम्। अत्रावसरे भवत्सु विराजमानं परमात्मानं नत्वा भवतां सर्वेषां स्वागतं च कृत्वा पुनरेकवारं विभोः मङ्गलं कामयन् मङ्गलाचरणपूर्वकम् अहं विवेकचूडामणिं प्रविशामि। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। भगवत्पादाः श्रीमच्छङ्कराचार्याः ब्रह्मतत्त्वस्य वैलक्षण्यं ब्रह्मतत्त्वस्य विलक्षणतां प्रतिपादयन्ति। कस्य ब्रह्मणः चिन्तनं कर्तव्यमस्ति एवं च एतद्ब्रह्मतत्त्वं कीदृशमस्ति तस्य परिचयं कारयन्ति। ध्यानसाधनाप्रकरणं चलति। ब्रह्मतत्त्वमसि भावयात्मनि अनया ध्रुवपङ्क्त्या अस्माभिः एतद् ज्ञातुं प्रयासः क्रियते यद् एतादृशस्य ब्रह्मतत्त्वस्य अस्माभिः नैरन्तर्येण चिन्तनं कर्तव्यमस्ति। अत्र अग्रिमः श्लोकः वर्तते। यद्विभाति सदनेकधा भ्रमान्नामरूपगुणविक्रियात्मना हेमवत् स्वयमविक्रियं सदा ब्रह्मतत्त्वमसि भावयात्मनि। आदौ पदच्छेदः। यत् विभाति सत् अनेकधा भ्रमात् नाम रूप गुण विक्रियात्मना हेमवत् अविक्रियं सदा ब्रह्म तत् त्वम् असि भावय आत्मनि। एवं प्रकारेण पदच्छेदं कृत्वा किं तात्पर्यम् एतस्य श्लोकस्य। पुनश्च
कथयन्ति कीदृशमिदं ब्रह्मतत्त्वम्। कीदृशस्य ब्रह्मतत्त्वस्य अनुसन्धानम् अस्माभिः कर्तव्यमस्ति। तर्हि अत्र तद्ब्रह्मतत्त्वम् एकमेव अस्ति, यद् विभाति, राजते, शोभते, प्रकाशितमस्ति, तेजस्वी अस्ति, किन्तु तत् सत्यमस्ति। एकमेव अस्ति, तदेकं सत्यमस्ति। कीदृशं सत्यं? तर्हि तत् सत्यं छलेन विद्धं नास्ति। शुद्धं सत्यं, पूर्णं सत्यं। यथा कदाचित् प्रश्नः भवति, किं सत्यमपि शुद्धम् अशुद्धं भवति? तर्हि सत्यस्य त्रयः प्रकाराः निर्दिष्टाः सन्ति। एकं सत्यं भवति पारमार्थिकं सत्यम्, एकं सत्यं भवति व्यावहारिकं सत्यं, तृतीयं च सत्यं भवति प्रातिभासिकं सत्यं। सत्यस्य एवं प्रकारेण त्रयः प्रकाराः वर्णिताः सन्ति। अत्र अस्माभिः कस्य सत्यस्य अनुसन्धानं कर्तव्यं? तर्हि उक्तं पारमार्थिकसत्यस्य अनुसन्धानं कर्तव्यं। तत् सत्यम् अनुसन्धेयम्। एतत् सत्यमस्ति, एतत् नाम ब्रह्मतत्त्वम्। इदं ब्रह्मतत्त्वं सत्यमस्ति, एकमेव अस्ति। एवं च एकं सद्विप्रा बहुधा वदन्ति इति न्यायेन पुनः तत् सत्यम् एकं, तद् ब्रह्म एकं, किन्तु भ्रमकारणेन, भ्रमात् अत्र विविधानि रूपाणि दृश्यन्ते सत्यस्य, ब्रह्मणः। तर्हि भ्रमात् विविधानि रूपाणि दृश्यन्ते, अर्थात् तर्हि अत्र भ्रमस्य स्पष्टता कृता वर्तते। भ्रमः अर्थात् किम्? तर्हि उक्तं भ्रमकारणेन विविधानि रूपाणि प्रतीयन्ते, अपि तु न भवन्ति, अपि तु प्रतीयन्ते। तर्हि अत्र भ्रमस्य स्पष्टता कृता अस्ति। किं कथयन्ति? तर्हि सुवर्णवत् इति एकम् उदाहरणं प्रदत्तं। हेमवत् स्वयम् अविक्रियं सदा। अत्र उक्तं हेम नाम सुवर्णं, स्वर्णं, स्वर्णमप्यस्ति, सुवर्णमप्यस्ति। हेमवत्, सुवर्णवत्। वस्तुतः इदं ब्रह्मतत्त्वं सुवर्णवत् अणिशुद्धं परिशुद्धं वर्तते, किन्तु तत्रापि कदाचित् भ्रमः भवति। कश्चित् जनः सुवर्णं धारयति, तर्हि वर्तमानकाले तु भ्रमः भवति यदिदं सुवर्णं पूर्णं सत्यमस्ति वा, अत्र किमपि मिलितं वर्तते वा, मिथ्या सुवर्णमस्ति किन्तु वास्तविकसुवर्णवत् प्रतीयते। अस्माकमपि तादृशीरेव स्थितिः वर्तते। ब्रह्मतत्त्वम् अविक्रियं सत्यम् एकं पूर्णं शुद्धम् अस्ति, किन्तु भ्रमात्, भ्रमवशात्, भ्रमकारणेन तत्र भेदानां कल्पना क्रियते। तर्हि अत्र भ्रमः केन कारणेन भवति? तर्हि तत्र विकारत्वे सति अत्र त्रयं दर्शितं। भ्रमात् वा भ्रमस्य अत्र त्रीणि कारणानि प्रदत्तानि। नाम, रूपं, गुणः इति त्रिभिः
भ्रमः जायते। त्रिविधः भ्रमः। तर्हि पुनरेकवारमहं दार्शनिकग्रन्थं पञ्चदशीं स्मरामि। कः सः ग्रन्थः? एकः दर्शनशास्त्रस्य एकः उत्तमः ग्रन्थः अस्ति। भाति प्रियं रूपं नाम चेत्यंश पंचकम् आद्यत्रयं ब्रह्मरूपं मायारूपं ततोद्वयम्। अत्र पंचवस्तूनि प्रतिपादितानि, तत्र वस्तुत्रयं नाम ब्रह्म, वस्तुद्वयं नाम माया इति स्पष्टं कृतम्। अस्ति भाति प्रियमिति सच्चिदानन्दरूप, तस्यैव नामान्तरेण अत्र उक्तं वर्तते। किन्तु अस्ति भाति प्रियं नाम रूप, नाम इति एका माया, रूपम इति द्वितीया माया, अत्र तृतीयमपि योजितं गुणः। तर्हि नाम रूप गुण विक्रियात्मना इति अत्र प्रोक्तम्। नाम्ना रूपेण गुणेन अत्र विकृतिः दृश्यते। तर्हि प्रश्नः भवति, किं यत्र यत्र नाम आगच्छति, यत्र यत्र रूपम् आगच्छति, यत्र यत्र गुणः आगच्छति, तत्र तत्र विकृतिः अस्ति, तत्र तत्र भ्रमः अस्ति। तर्हि शास्त्रेषु उक्तं वर्तते यद् भगवतः यावन्ति नामानि सन्ति तानि सर्वाण्यपि नामानि गुणाधारेण, कर्माधारेण, लीलाधारेण तानि नामानि जातानि सन्ति। अस्माकं स्थितिः तादृशी नास्ति। भगवतः श्रीकृष्णस्य एकं नाम भवति गोविन्दः। तर्हि एवमेव तद् नाम न भवति, तत्र काचिद् लीला भवति, कश्चित् गुणः भवति, तदनन्तरं तद् नाम जातमस्ति। भगवता श्रीकृष्णस्य अपरमेकं नाम भवति दामोदरः। तर्हि एवमेव इदं नाम न जातं, तस्य पृष्ठे काचिद् लीला वर्तते। तर्हि विष्णुसहस्रनाम्नि आगच्छति यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। तर्हि यानि नामानि गौणानि, तर्हि यदि अत्र वास्तविकं ज्ञानं नास्ति चेत् गौणानि इत्यस्य अर्थः अस्माभिः भिन्नः क्रियते। गौणानि नामानि तर्हि किं मुख्यानि अपि नामानि भवन्ति, यथा मुख्यं गौणं च भवति, तर्हि अत्र तादृशं नास्ति। गौणं नाम मुख्यं नाम इति नाम्नः द्वौ प्रकारौ स्तः, एतादृशं नास्ति। यानि नामानि गौणानि विख्यातानि, तर्हि अत्र गौणानि इति उक्तं वर्तते। विष्णुसहस्रनामस्तोत्रस्य पाठस्तु अस्माभिः पूर्वं कृतः एव स्यात्, श्रुतः एव स्यात्। तर्हि अत्र आगच्छति यानि नामानि मुख्यानि, तर्हि अपरमेकं स्तोत्रम् अवशिष्टमस्ति यस्मिन् स्तोत्रे मुख्यानि नामानि स्युः, यथा एतस्मिन् स्तोत्रे गौणानि नामानि दत्तानि सन्ति। तर्हि एवं नास्ति। यानि नामानि गौणानि, गौणानि अर्थात् गुणाधारेण जातानि नामानि इति गौणानि। गुणानाम् आधारेण जातानि नामानि इति गौणानि। गुणाश्रितानि नामानि अर्थात् गौणानि। तर्हि भगवतः विविधानि नामानि सन्ति, किन्तु एकमपि नाम तादृशं नास्ति यस्य नाम्नः पृष्ठे परमात्मनः काचिद् लीला न स्यात्। सर्वेषु नामस्सु काचिद् लीला, कश्चिद् गुणः, किमपि वैशिष्ट्यमस्ति, किन्तु परमात्मानं विहाय यावन्तः पदार्थाः सन्ति तेषां सर्वेषामपि पदार्थानां
अपि नाम वर्तते, किन्तु तत् नाम अर्थात माया, तत् नाम अर्थात विकारः। अस्माकं पुरस्तात् पुनरेकवारं कथयामि, भगवन्तं विहाय ब्रह्मतत्त्वं विना अन्यद् यत्किमपि अस्ति तेषां सर्वेषामपि नाम वर्तते, किन्तु तत् नाम भिन्न, परमात्मनः बहूनि सन्ति नामानि रूपाणि च सुतस्यते गुणकर्मानुरूपाणि तान्यहं वेदनो जनाः इति श्रीमद्भागवत महापुराणे दशमस्कन्धे गर्गाचार्यः वदति, यदा कृष्णबलरामयोः नामकरणसंस्कारः भवति। बहूनि सन्ति नामानि, केवलं नामानि सन्ति इति न, पुनः अग्रे उक्तम्, अत्र त्रयः विकाराः दर्शिताः सन्ति। के ते त्रयः विकाराः? तर्हि एकः प्रथमः विकारः अस्ति नाम, द्वितीयः विकारः अस्ति रूपं, तृतीयः विकारः अस्ति गुणः। बहु महत्वपूर्णः अयं विषयः वर्तते। यदि ध्यानेन सावधानेन न श्रूयते चेत् पुनः अत्र भ्रमेपि भ्रमः भवति वा भ्रमेपि भ्रमः भविष्यति। तर्हि नाम इति एकः विकारः, रूपम् इति एकं विकारं, गुणः इति एकः विकारः। आम्, परमात्मनः विषये न, ब्रह्मतत्त्वविषये न, अपितु अस्माकं विषये एव। परमात्मनः नाम विकारः नास्ति, संस्कारः अस्ति। किमर्थं? तस्मिन् नाम्नि काचिद् लीला वर्तते। यदि अस्माभिः एकवारम् उच्यते श्री गोवर्धननाथ की जय, एवं प्रकारेण जय घोषः क्रियते, भगवतः एकं नाम आगच्छति गोवर्धननाथ, तर्हि तत्र सम्पूर्णस्य नाम्नः पृष्ठे गोवर्धनलीला अस्ति। परमात्मना यः पराक्रमः कृतः तस्य पराक्रमस्य एकेन शब्देन निरूपणं वर्तते। श्रीद्वारिकाधीश की जय इति उच्यते चेत् एतस्य तात्पर्यं भवति यत् भगवता कृष्णेन विवाहात् पूर्वं स्वकीया एका सुवर्णनिर्मिता नगरी स्थापिता। 100 वर्षाणि पुनश्च तत्र स्थित्वा शासनं कृतं। तादृशस्य श्रीकृष्णस्य जयघोषः अनेन शब्देन अनेन नाम्ना अस्माभिः क्रियते। तर्हि पुनरेकवारं, भगवतः यानि नामानि सन्ति तानि नामानि विकारपूर्णानि न सन्ति, संस्कारपूर्णानि सन्ति। कारणं सर्वेषु नामसु काचिद् लीला विराजते, कश्चित् पराक्रमः। अतः तत्र नाम्नः पृष्ठे विकारः नास्ति, रूपस्य पृष्ठे विकारः नास्ति, गुणस्य पृष्ठे विकारः नास्ति। किन्तु यदा जीवस्य चर्चा भवति, जगतः चर्चा भवति, तत्र यत्र यत्र नाम आगच्छति तत्र विकारः अस्ति। कारणं यावन्तः पदार्थाः सन्ति, येषां पदार्थानां नामानि सन्ति, तेषु सर्वेषु पदार्थेषु कालक्रमेण विकारः आगच्छति। अर्थात् एकः पदार्थः अस्ति यस्य नाम दत्तं दुग्धं, गोदुग्धं, धेनोः दुग्धं। तर्हि दुग्धे अस्माभिः एकः बिन्दुः स्थाप्यते तक्रस्य चेत् पुनः दधि भवति। तर्हि दधि अर्थात् किम् इति दार्शनिकपरम्परायाम् उच्यते चेत् दुग्धस्य विकारः इति दधि। तर्हि नामाभिधानं जातं, नामकरणं जातं दधि इति। पश्चात् दध्नः मन्थनं क्रियते चेत् भवति पुनः तस्मात् निर्गच्छति नवनीतं विकारः, दध्नः विकारः। पुनश्च तद् नवनीतम् उष्णं क्रियते
अग्नौ तपति तस्मात् भवति घृतम् विकारः। अस्माभिः विचार्यते पश्चात् तु घृतमेव भवति, किन्तु एतद् घृतमपि बहुकालं यावदेवमेव तिष्ठति चेत् तस्मिन् घृतेपि विकारः आगच्छति। प्रारम्भदशायाम् अस्माभिः उच्यते यद् इदं शुद्धं घृतं, किन्तु बहुकालः व्यतीतः भवति, पश्चात् तत् शुद्धं घृतमपि अशुद्धं घृतं भवति, अर्थात् तत्र विकारः आगच्छति। यत्र यत्र नाम अस्ति तत्र तत्र विकारः आगच्छति। विद्युत् अस्ति वा, फेनकम् अस्ति वा, शीतयन्त्रम् अस्ति वा, यत्किमपि अस्ति, सर्वेषु पदार्थेषु, सर्वेषां पदार्थानां नामानि, सर्वेषु पदार्थेषु कालक्रमेण विकारः आगच्छति। परमात्मनः यावन्ति नामानि सन्ति तेषु नामसु कदापि विकारः नागच्छति इति कृत्वा अत्र तस्य चर्चा नास्ति। जीवजगतोः चर्चा वर्तते। तद्वत् पुनः रूपं तर्हि रूपे अपि विकारः वर्तते। यः कोऽपि पदार्थः भवति तस्य पदार्थस्य एकं रूपं भवति, एकं स्वरूपं भवति, एका वास्तविकी स्थितिः भवति, किन्तु सा स्थितिः शाश्वती नास्ति, चिरन्तना नास्ति, दीर्घकालं यावत् नास्ति, तत्र परिवर्तनम् आगच्छति। रूपमपि तादृशं, रूपे जराया भयं, मनुष्यस्यापि एकं रूपं भवति, किन्तु एतद् रूपं सुरूपं लगति प्रारम्भदशायां, किन्तु अग्रे अस्माभिः विगतेषु श्लोकेषु इदं ज्ञातं वर्तते। किं ज्ञातमस्ति? तर्हि अत्रापि विकारः आगच्छति। शरीरसौन्दर्यम् एवमेव चिरं न तिष्ठति। तर्हि शास्त्रेषु रूपस्य चर्चा वर्तते, तद्वत् स्वरूपस्यापि चर्चा वर्तते, किन्तु अधिका चर्चा स्वरूपस्य वर्तते। स्वस्वरूपानुसन्धानं कर्तव्यमिति। रूपविषये न वर्णितं, स्वरूपविषये वर्णितं। रूपे विकारः अस्ति, स्वरूपे विकारः नास्ति। कारणं स्वरूपं नाम तद्ब्रह्मतत्त्वं, तदस्माकं स्वरूपमस्ति। अत्र रूपं कथितं वर्तते, रूपे विकारः अस्ति। तर्हि कुत्रचित् अस्माभिः उच्यते एतस्य रूपं बहु सुन्दरम् अस्ति। तर्हि सुन्दरं रूपम् अस्ति इत्यस्य तात्पर्यं कालक्रमेण एतद् रूपं गमिष्यति। कुत्रचित् उद्यानं गत्वा अस्माभिः विकसितं पुष्पम् अवलोक्यते चेत् पुष्पस्य रूपं कीदृशम् अद्भुतं भवति, किन्तु पुनः सायङ्काले गम्यते चेत् तत् पुष्पं तत्र न भवति, तस्य रूपं पूर्ववत् न भवति। तद्वद् अस्माकं स्थितिरपि वर्तते, स्थितिः। तर्हि एतद् रूपं चिरन्तनं नास्ति। रूपे जरायाः भयं, वृद्धावस्थायाः भयं वर्तते। तृतीयश्च विषयः अत्र प्रदत्तः वर्तते, गुणः। तर्हि शास्त्रेषु भगवतः गुणाः वर्णिताः सन्ति। किं तेषु गुणेषु विकारः वर्तते? न, तत्र विकारः नास्ति। तर्हि कुत्र विकारः अस्ति? तर्हि अत्र गुणशब्दः प्रयुक्तः, अत्रापि गुणशब्दः प्रयुक्तः। गुणशब्दस्य अर्थः सर्वेषु स्थानेषु समानः न भवति। यदि व्याकरणस्य विद्वांसः भवन्ति एवं च तेषां पुरस्ताद् अस्माभिः गुणशब्दस्य प्रयोगः क्रियते चेत् ते विचारयन्ति अदेङ्गुणः आद्गुणः। व्याकरणशास्त्रे सूत्रमस्ति अदेङ्गुणः आद्गुणः। तर्हि तत्र गुणशब्दस्य तादृशः अर्थः भवति। साहित्यशास्त्रस्य विद्वांसः भवन्ति, तेषां पुरस्ताद् अस्माभिः गुणशब्दस्य प्रयोगः क्रियते चेत् माधुर्य ओजप्रसाद इति गुणः वा एते गुणाः। पुनश्च ये पौराणिकाः भवन्ति तेषां पुरस्ताद् अस्माभिः गुणशब्दस्य प्रयोगः क्रियते चेत् सत्त्वगुणः, रजोगुणः, तमोगुणः। तद्वत् न्यायशास्त्रस्य आचार्याः भवन्ति एवं च तर्कसङ्ग्रहग्रन्थानुसारम् उच्यते चेत् 24 गुणाः।
तत्र पुनः गुणशब्दस्य अर्थः भिन्नः। परमात्मनः विषये यदा गुणशब्दस्य चर्चा क्रियते चेत् श्रीमद्भागवत महापुराणे 11 स्कन्धे उक्तं वर्तते यत् पृथिव्यां यत्किमपि वर्तते तत्सर्वं परिगणयितुं शक्यते, किन्तु परमात्मनः गुणान् गणयितुं न शक्यते। असितगिरिसमं स्यात् कज्जलं सिन्धुपात्रे सुरतरुवरशाखा लेखनी पत्रमूर्वे लिखति यदि गृहीत्वा तथापि तव गुणानाम् ईशपारं न याति। तर्हि तत्रापि गुणशब्दः प्रयुक्तः वर्तते। सः गुणः अत्र विकारयुक्तः नास्ति। तर्हि विकारयुक्ता स्थितिः नास्ति। तादृशी स्थितिः अर्थात भगवद्गुणाः एवं च भगवतः धैर्यं। भगवतः धैर्ये एवं च भगवतः ये गुणाः सन्ति तेषु गुणेषु विकारः नास्ति। विकारहेतौ सति विक्रियन्ते येषां न चेतांसि त एव धीराः। येषां चित्ते विकारः नास्ति ते धीराः इति उक्तम्। अत्र गुणशब्दस्य चर्चा भवति, किन्तु मानवीय समाजे मनुष्यपरम्परायां जगति जीवलोके मृत्युलोके गुणशब्दस्य कः अर्थः भवति? तर्हि अत्र गुणशब्दस्य अर्थः भवति यस्य विपरीतः शब्दः वर्तते दोषः। गुणदोषात्मिका सृष्टिः। गुणः आगच्छति चेत् दोषः आगच्छति। अस्माभिः उच्यते यद् एतस्य छात्रस्य वा एतस्य प्राध्यापकस्य वा एतस्य जनस्य अयम् एकः उत्तमः गुणः अस्ति। तर्हि अस्माभिः गुणः दृष्टः इत्यस्य तात्पर्यं भवति कस्यचित् दोषः अपि दृष्टः। वर्गे बहवः छात्राः भवन्ति। यदि प्राध्यापकः वदति यद् अयं छात्रः शान्तः अस्ति, सौम्यः अस्ति, तर्हि तस्य अर्थः भवति अन्यः कश्चित् छात्रः असौम्यः अस्ति, अशान्तः अस्ति। तर्हि अत्र गुणशब्दस्य अर्थः तादृशः कृतः वर्तते। अर्थात् गुणः भवति चेत् दोषः अपि भवति। द्वन्द्वः वर्तते। गुणदोषात्मिका सृष्टिः। अत्र गुणशब्दस्य तादृशः कश्चित् अर्थः कृतः वर्तते, अर्थात् सः विकारः। तर्हि नाम रूपं गुणः इति त्रयः विकाराः सन्ति। एतैः त्रिभिः एव अस्माभिः अधिकः कालः याप्यते। एतेषु त्रिषु स्थानेषु एव अस्माकं समयः गच्छति। कदाचित् नाम्नः पृष्ठे, कदाचित् रूपस्य पृष्ठे, कदाचित् गुणानां पृष्ठे। तर्हि अत्र भगवत्पादाः पुनः कथयन्ति नाम रूप गुण विक्रियात्मना। विक्रियात्मना अर्थात् विकारावस्थायां नाम्नः अपि कस्यचित् छात्रस्य उत्तमं नाम भवति, किन्तु तथापि तस्य मित्रं तस्यैव नाम्नः तादृशं स्वरूपं करोति, तेन प्रकारेण पुनः तम् आह्वयति। नाम सुन्दरं भवति, किन्तु तत्र पुनः विकारः, अर्थात् नाम्नः स्वरूपं तादृशं कृतं स एव जानाति। छात्रालये छात्राः निवसन्ति, अस्माकम् अनुभवः वर्तते यद् नाम भवति, किन्तु यदा छात्रालये कश्चित् छात्रः अन्यं छात्रम् आह्वयति चेत् तत्र शुद्धं नाम न उच्यते। तद्वत् अत्र नाम्नः विकारः इति विषयः वर्तते। नाम्नः विकारः अस्ति। यत्किमपि नाम भवति, यस्य कस्यापि नाम भवति,
तस्मिन् विकारः भवत्येव आगच्छत्येव। किन्तु ब्रह्मतत्त्वं कीदृशमस्ति? अत्र पुनः एकम् उदाहरणं दत्तम्। अनेन उदाहरणेन कदाचित् पुनः अधिका स्पष्टता भविष्यति। किम् उदाहरणं दत्तं? हेमवत् स्वयं विक्रियं सदा। ब्रह्मतत्त्वं हेमवत् अर्थात् सुवर्णवत् अविक्रियम् अस्ति, विकाररहितम् अस्ति। किन्तु सुवर्णात् यदा आभूषणानि निर्मीयन्ते पश्चात् तत्र विकारत्वम् आगच्छति। सुवर्णं सुवर्णमेव अस्ति, किन्तु सुवर्णात् यदि अस्माभिः कण्ठाभूषणं, कर्णाभूषणं, हस्ताभूषणं एवं प्रकारेण आभूषणं निर्मितं, पश्चात् तस्य आभूषणस्य किमपि नाम भवति, किमपि रूपं भवति, कश्चित् गुणः भवति। स्वयं सुवर्णं कदापि न कथयति यद् मां धरतु धरतु। अस्माभिः साक्षात् सुवर्णं न ध्रियते। इदानीं तु सुवर्णस्य तदागच्छति बिस्किट्। बिस्किट् संस्कृतभाषायाम् अयं शब्दः नास्ति, किन्तु सुवर्णस्य एकं स्थूलं रूपं भवति। तत् स्वयं सुवर्णमपि न वदति, एवं च अस्माभिः तत्स्वरूपेण सुवर्णमपि न ध्रियते। तस्मिन् सुवर्णे यदा विकारः आगच्छति, अर्थात् तस्मात् सुवर्णात् विविधानि आभूषणानि भवन्ति, पश्चात् आभूषणानि अस्माभिः ध्रियन्ते। तत्रापि आभूषणानि न वदन्ति यद् मां धरतु इति। वयं जानीमः यद् एतस्य आभूषणस्य इदं नाम। तस्य आभूषणस्य रूपं दृष्ट्वा अस्माभिः कथ्यते यद् एतस्य आभूषणस्य इदं नाम। एवं च तत्र कश्चित् गुणः वर्तते। सुवर्णे गुणः अस्ति, सुवर्णस्य मूल्यमस्ति, बाहुल्यमस्ति इति कृत्वा अस्माभिः तद् ध्रियते। किन्तु आभूषणरहितम् अर्थात् आकाररहितं सुवर्णाय आकारः न दीयते, तादृशी स्थितिः वर्तते ब्रह्मतत्त्वस्य। पश्चात् तत्र आगच्छति विकारः। यदा आकारः आगच्छति चेत् विकारः आगच्छति। यत्र आकारः अस्ति तत्र विकारः अस्ति। एवं च तत्र संस्कारस्य आवश्यकता भवति। इति कृत्वा भारतीयपरम्परायां संस्काराः अपि सन्ति। गर्भाधानं, पुंसवनं, सीमन्तो, जातकर्म च इत्यादि संस्काराः सन्ति। तर्हि अत्र किम् उक्तं? जगति नामाधारेण, रूपाधारेण, गुणाधारेण विकाराः भवन्ति। तर्हि नाम इति एकः विकारः, रूपम् इति द्वितीयः विकारः, गुणः इति तृतीयः विकारः। ब्रह्मतत्त्वविषये इत्थं नास्ति। तद्ब्रह्मतत्त्वं निर्मलं शुद्धं वर्तते। तत्र यानि नामानि सन्ति तेषु सर्वेषु नामसु गुणाः अपि सन्ति, रूपाणि अपि सन्ति। अत्र गर्गाचार्यः वदति बहूनि सन्ति नामानि, रूपाणि च सुतस्यते। नाम अपि वर्तते, रूपमपि अस्ति, किन्तु गौणानि, तानि नामानि गौणानि अर्थात् गुणाधारेण कृतानि नामानि सन्ति। एवमेव नामकरणसंस्कारः नास्ति भगवतः। अस्माकं नामकरणं यदा जातं तस्मिन् समये तु तादृशी कल्पना क्रियते यद् एतस्य नामकरणं यत् क्रियते तदनु एतस्य जीवनं भवतु। तद् नाम सार्थकं कर्तुम् अस्माभिः यात्रा कर्तव्या भवति। परमात्मनः यावन्ति नामानि सन्ति तानि सर्वाण्यपि नामानि सार्थकानि सन्ति। परमात्मना तत्तत् कार्यं, सा सा लीला, तत्सर्वम् आदौ एव कृतमस्ति, पश्चात् नाम जातम्। शुक्लः कृष्णः, शुक्लो रक्तस्तथा कृष्णः पीतः इदानीं कृष्णतां गतः। तर्हि सः शुक्लः अस्ति, रक्तः अस्ति, पीतः अस्ति, किन्तु इदानीं कृष्णः अस्ति। अत्र उक्तं पुनः बहूनि सन्ति नामानि, रूपाणि च सुतस्यते, किन्तु गुणकर्मानुरूपाणि। गुणकर्मानुरूपाणि
तान्यहं वेदनो जनाः गर्गाचार्य कथयति तत्सर्वम् अहं जानामि अन्ये न जानन्ति। भगवतः यत् नाम वर्तते तस्य नाम्नः पृष्ठे का लीला अस्ति, के गुणाः सन्ति, तस्य नाम्नः किं स्वरूपमस्ति, तस्य किं तात्पर्यमस्ति, तत्सर्वम् अहं वेद अहं जानामि, अन्ये न जानन्ति, अन्ये न जानन्ति। अतः अत्र उक्तं हेमवत् स्वयं विक्रियं सदा। अत्र सदा इति उक्तं। हेमवत् अर्थात् सुवर्णवत्, अविक्रियम्। अविक्रियं नाम अपरिवर्तनशीलं। तत्र विकारः नास्ति। विकाररहितत्वम् अविक्रियम्। तत्र विकारः नास्ति। कुत्र विकारः नास्ति? तर्हि ब्रह्मतत्त्वे विकारः नास्ति। अर्थात् ब्रह्मतत्त्वे विकारः नास्ति इति अस्माभिः उक्तम्। एतस्य अपरः पक्षः कः भवति? तर्हि अपरः पक्षः भवति ब्रह्मतत्त्वं विहाय यत्र यत्र नाम अस्ति, यत्र यत्र रूपमस्ति, यत्र यत्र गुणः अस्ति, तत्र तत्र विकारः अस्ति। नद्याः नाम अस्ति। गंगा, सिंधु, सरस्वती च यमुना, गोदावरी, नर्मदा, सर्वाण्यपि नामानि सन्ति। सर्वाः नद्यः सन्ति, नामानि सन्ति। सर्वासां नदीनां रूपमप्यस्ति, सर्वासां नदीनां गुणाः अपि सन्ति। किन्तु कालक्रमेण तत्र विकारः आगच्छति। कदाचित् गंगा मलिना भवति, गंगा मलिना भवति, आम् गंगा मलिना भवति। तर्हि तत्र अविक्रियत्वं नास्ति। परमात्मनः यत् स्वरूपम् अस्ति, परमात्मनः यद् नाम अस्ति, परमात्मनः यः गुणः अस्ति, एतत्त्रयमेव परमात्मनः अविक्रियम्। तादृशस्य अविक्रियतत्त्वस्य ब्रह्मतत्त्वस्य त्वया आत्मनि चिन्तनं कर्तव्यम् इति भावय। ब्रह्मतत्त्वमसि भावय। अत्र भगवत्पादाः कथयन्ति। तर्हि नाम रूप गुण इति त्रिभिः एतेषु त्रिषु विकारः। अर्थात् ब्रह्मतत्त्वे न विकारः। उदाहरणेन, एकेनैव उदाहरणेन एतत् स्पष्टं कृतं भगवत्पादैः। सुवर्णस्य उदाहरणं दत्तं। तर्हि यथा यथा अस्माभिः एतस्मिन् विषये चिन्तनं क्रियते, जागृतदृष्ट्या जगतः अवलोकनं क्रियते चेत् ज्ञातुं शक्यते यत् अत्र अयमयं विकारः अस्ति, अयं विकारः अत्र अस्ति। सर्वेषु पदार्थेषु समुद्रः भवति वा, वृक्षः भवति वा, पर्वतः भवति, यस्य यस्य नाम अस्ति तस्य तस्य रूपम् अस्ति, तत्र तत्र तस्य तस्य गुणः अपि अस्ति चेत् तस्य तस्य दोषः अपि स्यात्। तस्य तस्य कालक्रमेण रूपं नष्टमपि भवति। तर्हि सर्वेषु पदार्थेषु ब्रह्मतत्त्वम् अस्ति चेत् पुनः एतादृशस्य ब्रह्मतत्त्वस्यापि नाम्नि विकारः भवितुमर्हति। सर्वेषु तत्त्वेषु, सर्वेषु स्थानेषु, सर्वेषु पदार्थेषु, सर्वेषां पदार्थानां रूपमस्ति। यत्र यत्र रूपमस्ति सर्वत्र ब्रह्मतत्त्वं व्याप्तमस्ति चेत् तद् रूपमपि किं विक्रियं भवितुमर्हति? एतद् ज्ञातुं चतुश्लोकी भागवते तृतीयः श्लोकः अत्र सहायं करोति। यथा महान्ति भूतानि भूतेषु चावचेष्वनु प्रविष्टान्यप्रविष्टानि तथा तेषु न तेष्वहम्। अत्र प्रविष्टान्यप्रविष्टानि तथा तेषु न तेष्वहम् इति वाक्यं महत्त्वपूर्णम्। अत्र सम्पूर्णतया तस्य वाक्यस्य अर्थानुसन्धानं कर्तुं शक्यते, तेन ज्ञानं भविष्यति। सर्वेषु पदार्थेषु परमात्मा अस्ति, किन्तु यदि सर्वेषु पदार्थेषु परमात्मा अस्ति चेत् किमर्थं सर्वेषु पदार्थेषु विकारः आगच्छति? किन्तु तत्र अस्ति तथापि तत्र नास्ति। अत्र तथा उक्तं वर्तते।
तर्हि ब्रह्मतत्त्वं विहाय यद्यत् तत्त्वमस्ति तत्र तत्र तस्य नाम अस्ति, तस्य तस्य रूपमस्ति, तस्य तस्य गुणः अस्ति। तर्हि यस्य गुणः अस्ति तस्य दोषः अपि भवति। ब्रह्मतत्त्वे गुणः अपि नास्ति, दोषः अपि नास्ति, किन्तु तद् ब्रह्मतत्त्वं यदा रूपं गृहीत्वा आगच्छति चेद् राक्षसाः दैत्याः तत्र दोषान् पश्यन्ति, गुणान् न पश्यन्ति। यथा भीष्मपितामहः कथयति महाभारते, भगवन्तं श्रीकृष्णं दृष्ट्वा सहस्रनामानि उक्तानि, विश्वं विष्णुर्वषट्कारो भूतभव्य भवत्प्रभुः भूतकृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदान्यता प्रधानपुरुषेश्वरः। एवं प्रकारेण तत्र पितामहेन भीष्मेण देवव्रतेन विविधानि नामानि उक्तानि, गुणाधारेण लीलाधारेण नामानि उक्तानि, किन्तु येन भीष्मेण नामानि गुणाधारेण उक्तानि पुनश्च अपरे पक्षे अस्माभिः विचार्यते चेत् पुनः सः शिशुपालः आगच्छति, भगवतः गुणान् न पश्यति, दोषान् पश्यति, एवं च सः शिशुपालः अन्यानि नामानि वदति। किमिदं? तर्हि मूलं स्वरूपं यदस्ति तत्र विकारः नास्ति, किन्तु तद् मूलं स्वरूपम् अन्यद् रूपं धृत्वा आगच्छति, तदानीं तत्र आगच्छति दोषः, तदानीं तत्र आगच्छति विकारः। इयमेव चर्चा अत्र एतस्मिन् श्लोके बहु सुष्ठुतया सुचारुतया भगवत्पादैः कृता वर्तते, किन्तु कालः अत्र समाप्तः। पुनः एतस्मिन् विषये चर्चा भविष्यति सोमवासरे। अद्य एतावदलं। द्वाभ्यां श्लोकाभ्यां सत्रमिदमस्माभिः भगवच्चरणयोः समर्प्यते। धर्मस्य विजयो भूयाद् धर्मस्य पराभवः प्राणिनां चैव सद्भावः भूयाद्विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। ॐ